ओम स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतार वरिष्ठाय रामकृष्णाय ते नमः। नमः श्री इतिराजाय विवेकानंदसूरये सत्सित्सुखस्वरूपाय स्वामिने तापहारिणे। सर्वेषां कृते नमस्कारः। संस्कृत भारती प्रांतीय सम्मेलन संदर्भे आगतेभ्यः सर्वेभ्यः कार्यकर्तृभ्यः मम अभिवन्दनानि। भवन्तः सर्वे संस्कृत भाषायाः प्रचार कार्ये निरताः। मम पुरतः संस्कृत भाषज्ञाः सर्वे अहं संस्कृतेन भाषणं कर्तुं समर्थः न। पुनरपि राजेश प्रभु महोदयेन सूचितं भाषणं कर्तुम् एतत् स्वीकृत्य अहं भाषणं मम संस्कृत भाषा अध्ययन प्रयाणः बहु स्वल्पः। अहं संस्कृत भाषा पठितुं प्रयत्नं कुर्मः अस्मि। संस्कृत कार्यकर्तॄणां संस्कृत भारत्याः बहु प्रशंसनीयः। अंतर्जाल माध्यमेन स्थापितं कोर्सेस् प्रवेश परिचय शिक्षा कोविदा बहु प्रयोजनकारी अस्ति। छात्राः सुलभमेन अवगन्तुं शक्यम्। अहमपि वर्षद्वयमेव तत् कार्यक्रमे भागस्वामी अभवत्। कोविदपर्यन्तं पठितवान्। अहं संस्कृत भाषे भाषणं कर्तुं समर्थं नास्ति। यत्र एतत् किञ्चित् स्वल्प भाषणं एव करोमि। संस्कृत भाषा अस्माकं भाषा। संस्कृत भाषा सर्वेषां भाषा। संस्कृत भाषा समृद्ध भाषा। विकसित भारतस्य भाषा संस्कृत भाषा भवतु। वयं संस्कृतं पठामि, संस्कृतं वदामि। जयतु संस्कृतं, जयतु भारतम्। ओम निरंजनं नित्यमनन्तरूपं भक्तानुकंपां धृतविग्रहं वै ईशावतारं परमेशमीड्यं तं रामकृष्णं शिरसा नमामि। धन्यवाद।